व्याख्या मुद्रां करसरसिजे पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अमलानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। पूर्वदिने अतिशायने तविष्ठनौ सूत्रस्य विषये विचारः सञ्जातः। अद्य वयं द्विवचन विभज्योपदे तर्वीयसूनौ इति सूत्र विषये वयं विचारं कुर्मः। तो हि साम्प्रतं महाभाष्यस्य पंचमाध्यायस्य तृतीयपादस्य व्याख्यानं चलति। तेन अद्य द्विवचन विभज्योपदे तर्वीयसूनौ अजादिगुणवचनादेव एवं प्रशस्यस्य शः एतेषां सूत्राणां विचारः प्रवर्तते। द्विवचन विभज्योपदे तर्वीयसूनौ इति सूत्र विषये काशिकाकारः वदति द्वयोः अर्थयोः वचनं द्विवचनम्। अत्र द्विवचन शब्दस्य किं तात्पर्यं तद्विषये वक्ति काशिकाकारः द्वयोः अर्थयोः वचनं द्विवचनम्। एवमेव विभज्य पदार्थः कः? विभक्तव्यः विभज्यः। यह विभक्तव्यः वर्तते स एव विभज्यः वर्तते। तो एवं द्विवचनोपपदे विभज्योपपदे यह एवं भूतः शब्दः तस्मात् तरप् प्रत्ययः इयसुन् प्रत्ययः इति एतौ प्रत्ययौ भवतः। अत्र विभज इत्युक्ते विभज्य इति कथम् अत्र वर्तते? दधाति तत्र काशिकाकारः निपातनात् यद् भवति। अत्र निपातनात् यत् प्रत्ययः तेन विभज्य इति भवति। विभज इति वक्तव्यः। द्व्यर्थे विभज्ये च उपपदे प्रातिपदिकात् तिङन्तात् च अतिशायने तरप् प्रत्ययः ईशान प्रत्यय इति एतौ प्रत्ययौ भवतः। एतौ तर्वीयसूनौ प्रत्ययौ तम प्रत्ययस्य इष्ठन् प्रत्ययस्य च अपवादौ भवतः। तत्र प्रश्नः भवति यतो हि अत्र उपपदत्वेन अत्र द्विवचनस्य विभज्य इत्यस्य च कथनं वर्तते। प्रत्ययस्य च तरप् प्रत्ययस्य ईसुन् प्रत्ययस्य कथनं वर्तते। तेन यथासङ्ख्यं देशः समानाम् इति व्यवस्थया अत्र यत् प्रातिपदिकं द्विवचनोपपदं तस्मात् तरप् प्रत्ययः, यत् प्रातिपदिकं विभज्योपपदं तस्मात् इयसुन् प्रत्ययः इति यथासङ्ख्यम् अत्र करणीयम्। उच्यते न करणीयम्। कथमिति? यथासङ्ख्यमत्र न विवक्ष्यते।
यथासङ्गत्र विवक्षा नास्ति। अतः अत्र न तत्र यथासङ्ख्यं कार्यं भवति। फलतः द्विवचनोपपदादपि तरप्रत्ययः ईयुसन् प्रत्ययः इति द्वौ प्रत्ययौ भवतः। एवं भज्योपपदात् प्रातिपदिकादपि तरप्रत्ययः ईयुसन् प्रत्ययः इति उभौ प्रत्ययौ भवतः। अत्र प्रयोगः कः वर्तते इति विषये उच्यते द्वौ इमौ आढ्यौ अनयोः अतिशयेन आढ्यः आढ्यतरः। द्वौ इमौ आढ्यौ अनयोः अयम् अनयोः अतिशयेन आढ्यः इति आढ्यतरः। तो अत्र आढ्यतर इति विषये अत्र द्विवचनेन विभाजनं वर्तते। एवमेव इमौ द्वौ अपि सुकुमारौ अनयोः अतिशयेन सुकुमारः अनयोः अयम् अतिशयेन सुकुमारः इत्युक्ते सुकुमारतरः। तो एवं अत्र विभज्यो तत्र द्विवचन विषये अत्र वर्तते प्रयोगः आढ्यतरः सुकुमारतरः। एवमेव एतौ द्वावपि पचतः तत्र अयं सुष्ठु पचति अतिशयेन वा पचति इति पचतितराम् एवं जल्पतितराम् एवं रूपेण एते प्रयोगाः भवन्ति तरप्रत्यय विषये। एवं ईयुसन् इत्यपि विषये प्रयोगः द्वावपि इमौ पटु अयम् अनयोः अतिशयेन पटुः इति पटीयान्। एवं द्वावपि एतौ लघु अयम् अनयोः अतिशयेन लघुः इति लघीयान्। एवं एते प्रत्ययाः तत्र द्विवचनोपपद विषये संजातः। विभज्य चोपपदे अत्र प्रयोगः भवति माथुराः पाटलिपुत्रकेभ्यः अतिशयेन आढ्यः इति आढ्यतरः एवं दर्शनीयतरः। एवं माथुराः पाटलिपुत्रकाः अतिशयेन पटवः इति पटीयांशः अतिशयेन लघवः इति लघीयांशः। तो एवं अत्र बहुत्वेन विवक्षा वर्तते। अतः विभज्य उपपदे एते प्रयोगाः भवन्ति। पूर्वं ये प्रयोगाः द्वावपि इमौ पटु अनयोः अतिशयेन अयं पटुः इति पटीयान् इति विषये अत्र तत्र द्विवचनोपपद विषये एते प्रयोगाः। तो एवं रूपेण एतस्य सूत्रस्य प्रयोग विषयता अत्र काशिकाकारेण दर्शिता। पश्यामस्तावत् भाष्यग्रन्थे कीदृशः विचारः प्रवर्तते। पूर्वं सूत्रस्य विषये एव अत्र प्रदीपकारः किञ्चित् वक्ति। सः कथयति द्विवचनं च विभज्यं च इति द्विवचन विभज्यम् अर्थात द्विवचनं च विभज्यं च अनयोः समाहारः द्विवचन विभज्यम्। अत्र द्विवचन विभज्य इति विषये अत्र समाहारद्वन्द्वः निपातनाद् भजेः विपूर्वात् अत्र यत् प्रत्ययः द्विवचन विभज्यं च तदुपपदम् इति कर्मधारय समासः अत्र वर्तते। तस्मिन् सति तिङन्तात् सुबन्तात् च अतिशायने तरवीय सुनौ एतौ प्रत्ययौ भवतः। तस्मिन् सति तिङन्तात् सुबन्तात् च अतिशायने तर प्रत्ययः येषु प्रत्ययो भवतः। तच्च उपपदं कुत्र प्रयुज्यते किम तस्मात् प्रातिपदिकात् तत्र द्विवचनस्य प्रयोगः भवतु। द्विवचन विशिष्टं प्रयोग प्रातिपदिकं स्यात् विभज्य विशिष्टं वा प्रातिपदिकं स्यात् इति वा वर्तते। एवं न तच्च उपपदं विग्रहवाक्ये एव प्रयुज्यते न तु वृत्तौ। तर्हि
तदर्थः कथं प्रतीयेत? तो वृत्तौ तो गतार्थत्वात् न अवश्यं प्रयुज्यते। वृत्तौ तो वृत्त्यैव तस्य अर्थस्य लाभः भवति। तर्हि अत्र प्रश्नः भवति, पुनः अत्र द्विवचन विभज्य विषये इति प्रयोगः स्यात्। उपपद इति पदस्य प्रयोगः कथं वर्तते? उपपद इति शब्दस्य तु तादृशमेव तात्पर्यं भवति यत् प्रातिपदिकेन सह तस्य प्रयोगोऽपि स्यात् इति उपपदपदार्थः अत्र प्रायः सर्वत्र उच्यते। यथा अत्र कर्मण्यण् इति सूत्रेण अण् प्रत्ययः भवति, तत्र कर्मण्युपपदे धातोः तत्र प्रत्ययः भवति अणादि प्रत्ययः, तेन कुम्भकारः प्रभृति प्रयोगाः प्रवर्तन्ते। तत्र कुम्भ इत्यस्य तत्र द्वितीयान्तस्य या कर्मसंज्ञकस्य पूर्वं प्रयोगः भवति। तो एवं रीत्या अत्र उपपदं किमर्थम् अत्र दत्तं वर्तते? यदा एतस्य वृत्तौ प्रयोगः न भवति इति प्रश्नः जागर्ति, तत्र उच्यते अत्र उपपदग्रहणं विस्पष्टार्थं, विशेषेण स्पष्टार्थं तत्र वर्तते उपपदपदं, किन्तु तत्र प्रयोगाय न वर्तते। तस्य प्रयोगः भवति किन्तु विग्रहवाक्ये भवति, न तु वृत्तिवाक्ये। एवम् अत्र विचारणीयं वर्तते। अत्र यत् प्रदीपकारः निपातनाज् भजेः विपूर्वात् यत् प्रत्ययः इत्युक्तवान्, तद्विषये अत्र नागेशः किंचित अन्यत् वक्ति। सः कथयति एवंच लोके विभाज्य शब्दस्य साधुत्वं चिन्त्यम्। अत्र लोकेपि विभाज्य इति शब्दः यः प्रयुज्यते सप्रयोगोऽपि तत्र चिन्तनीयः वर्तते। कथमिति चिन्तनीयं भवति। ण्यत्यपि विभाग्यम् इत्यस्य आपत्तेः, यदि यदा णित् स्यात् तत्र कुत्वं स्यात्, तेन विभाज्यम् इति न स्यात्, विभाग्यम् इति स्यात्। अतः विभज्य इत्येव शब्दः साधु करणीयः। यदा अत्र उच्यते वृत्तौ च गतार्थत्वात् नावश्यं प्रयुज्यते, द्व्यर्थादेर्बुद्धिस्थत्वे एव तरप्रत्ययः। यदा द्वित्वाद्यर्थस्य बुद्धिस्थतया प्रयोगः भवति तदैव तरप्रत्ययस्य युष्मत् प्रत्ययस्य सिद्ध भवति। तरवान्तेन प्रयोगेणैव द्विवचनस्य अर्थस्य प्रतीतिः स्वयमेव भवति इति कृत्वा तत्र तस्य शब्दस्य प्रयोगः न क्रियते। एवम् अग्रे अत्र भाष्यकारः एतद्विषये चिन्तयति। द्विवचन इत्युच्यते तत्र इदं न सिद्ध्यति। दन्तोष्ठस्य दन्ताः स्निग्धतराः, पाणिपादस्य पादौ सुकुमारतरौ, अस्माकं च देवदत्तस्य च देवदत्तः अभिरूपतरः इति प्रयोगः न स्युः। कथं न स्युः? दन्तोष्ठस्य दन्ताः स्निग्धतराः। अत्र द्विवचनपदस्य पारिभाषिक द्विवचनपरत्वे दन्तोष्ठस्य पाणिपादस्य अत्र तु न वर्तते द्विवचनत्वं। यतोहि अत्र यः समासः तेन प्राणित्वे सेनाङ्गान्विते एकवत् भावः वर्तते। दन्ताश्च ओष्ठौ च इति दन्तोष्ठम्। तो एवं रूपेण अत्र द्विवचनस्य प्रयोगः नास्ति दन्तोष्ठस्य इति। अन्यथा दन्तोष्ठौ तत्र दन्ताः स्निग्धतराः इति प्रयोगः स्यात्। एवं पाणि च पादौ च अत्रापि समासे सति एकवत् भावात् पाणिपादम् इति भवति, षष्ठ्यां पाणिपादस्य इति भवति। तो अत्र द्विवचनान्तः प्रयोगः नास्ति। तर्हि कथम् अत्र
दन्तास्निग्धतरः अत्र स्निग्ध शब्दात् अत्र तरप् प्रत्ययः, सुकुमार शब्दात् अत्र तरप् प्रत्ययः कथं स्यात्? एवं अस्माकं च देवदत्तस्य देवदत्तः विरूपतरः, अत्र अस्माकम् इति बहुवचनं वर्तते। कथमिति? यतो हि एकत्वं न प्रयुञ्जीत गुरावात्मनि चेश्वरे इति कृत्वा यदा आत्मनि कृते अत्र बहुत्वस्य प्रयोगः क्रियते तदा अस्माकं च देवदत्तस्य देवदत्तः विरूपतरः इति प्रयोगः न स्यात्। इत्येवं रूपेण अत्र प्रश्नः सञ्जातः है। अत्र कैयटोपि तथैव व्याख्याति। सः कथयति पारिभाषिक द्विवचनाश्रयः पूर्वपक्षः। अत्र द्विवचनं तु वर्तते किन्तु पारिभाषिकः वर्तते एकवद्भावात् तत्र एकवचनं वर्तते। अर्थाश्रयः तु उत्तरपक्षः, अर्थात् अर्थम् आश्रित्य तु उत्तरपक्षः वर्तते। एवमेव तत्र अस्माकम् इत्यत्र अस्मदो द्वयोश्च इत्येकस्मिन् अत्र एकवद्भावः वर्तते, अत्रापि एकवद्भावः वर्तते। अत्र अग्रे तत्र भाष्यकारः कथयति यदि पुनः द्व्यर्थोपपदे इत्युच्येत तत्र अयमप्यर्थः विभज्योपपदग्रहणं न कर्तव्यं भवति। यदा द्व्यर्थोपपदे इति उच्यते तद्व्यर्थम् अत्र दन्तोष्ठस्य पाणिपादस्य अस्माकं देवदत्तस्य च अत्र द्व्यर्थोपपदत्वं वर्तते, तर्हि न कश्चन दोषः। तत्र अयमप्यर्थः स्यात् यद् विभज्योपपदग्रहणमेव न कर्तव्यं भवति। तेन इहापि सांकाश्येभ्यः पाटलिपुत्रकाः अभिरूपतराः इति द्व्यर्थोपपदे इत्येव सिद्धम्। तत्रापि तत्र विभज्योपपदग्रहणस्य आवश्यकता न स्यात्। अर्थात् पूर्वोक्तेषु उदाहरणेषु क्वचित् राशिद्वयापेक्षस्य कदाचित् अर्थद्वयापेक्षस्य द्व्यर्थस्य विद्यमानत्वात् प्रत्ययः सिद्धः एव स्यात्। तर्हि सांकास्य पाटलिपुत्रक राशिद्वय संभवात् तदा तथा भवितुमर्हेत्। भाष्यकारः अत्र पूर्वं यः पूर्वपक्षः अत्र दत्तः वर्तते तद्विषये वक्ति दैवं जातीयकः द्व्यर्थता शक्या विज्ञातुम्। एवं भूताया द्व्यर्थता अत्र वर्तते स न विज्ञातुं शक्या। इह प्रसज्येत सांकाश्यानां पाटलिपुत्रकाणां च पाटलिपुत्रकाः विरूपतमाः इत्यपि स्यात्। अतः अवश्यं खलु विभज्योपपदग्रहणम् अत्र करणीयम्। यो हि बहूनां विभागः तदर्थं सांकाश्येभ्यः पाटलिपुत्रस्य मात्रा अभिरूपतरः इति एतदर्थम् अत्र विभज्योपपदम् इति स्यात्। अन्यत्र विषये यत्र द्विवचनेन विग्रहः कुत्रचित् वर्तते तर्हि द्व्यर्थोपपाद इत्यस्य द्विवचनोपपदे इत्यस्य अत्र आवश्यकता वर्तते। तत्र प्रश्नः भवतु नाम सांकाश्यकेभ्यः पाटलिपुत्रस्य मातुराः अभिरूपतराः आढ्यतराः वा इति करणीयम्। किन्तु यद्व्यर्थोपपदे इति विषये चिन्तनं जातं दन्तोष्ठस्य दन्ताः स्निग्धतराः पाणिपादस्य पादौ सुकुमारतरौ इति विषये तद्वक्तव्यं वा न वा वक्तव्यम् इति प्रश्नः पूर्वकथितः पुनः जागर्ति। अत्र विषये पूर्वं भाष्यदृष्ट्या अत्र प्रदीपकारः विचारयति सांकास्यानामिति पाटलिपुत्रिकाणां च पाटलिपुत्रकाः विरूपतमाः इति इत्यापि प्रसज्येत इति विषये यच्चिन्तनं तस्य व्याख्यानं करोति कैयटः। अत्रापि राशिद्वयस्य सद्भावात् तरप् स्यात् तम न भवेत्। सांकास्यावयवः समुदायः
सांकाश शब्देन कथ्यते। पाटलिपुत्रक अवयवश्च पाटलिपुत्रक शब्देन कथ्यते। एवं निर्धारण अनयोः उपपद्यते। फलतः अत्र न दोषः कश्चन। बहुनां विभागः इत्यत्र किं तात्पर्यं भवति? यत्पूर्वं भाष्यकारेण उक्तम्, अत्र यो हि बहुनां विभागः तदर्थम् अत्र विभज्योपपदग्रहणं करणीयं वर्तते। तद्विषये कथयति। बहुनां राशीनां मध्यात् एकस्य राशेः यत्र विभागः तत्र तत्र त्रयादि सद्भावात्, तत्र त्रयादि संभवः भवति। तत्र तरप् प्रत्ययः न भवति। अग्रे पुनः एव द्व्यर्थोपपद विषये यच्चिन्तनं तद्विषये कैयटः कथयति। नैवं जातीयकाः नैवं जातीयिका द्व्यर्थता इत्यादिना अतिप्रसंगोद्भावनेन अस्य पक्षस्य दूषितत्वात् कथं पुनः अंगीकरणम् इति यः पक्षः उत्थापितः तद्विषये कैयटः समादधाति। अत्र दोषः नास्ति। यह राशिद्वयापेक्षां द्व्यर्थताम् आश्रित्य आचारदीशीयेन यदि पुनः इत्याद्युक्तं तत्राप्ययमर्थः इति च ततः आचार्येण नैवं जातीयकाः इति राशिद्वयापेक्षया द्व्यर्थता दूषिता ततो अन्या द्व्यर्थता आचार्यस्य अभिमता इति ज्ञात्वा अतत्तर्हि द्व्यर्थोपपद इति वक्तव्यं वा न वा वक्तव्यम् इति विचारः अत्र सञ्जातः। अत्र एतद्विषये भाष्यकारः कथयति न वक्तव्यम्। नेदं पारिभाषिकस्य द्विवचनस्य ग्रहणम्। अत्र द्विवचनेन द्विवचनैकवचने इत्यत्र यः द्विवचन शब्दः तत्र कथितः वर्तते तस्य ग्रहणम् अत्र न क्रियते। केन तर्हि कीदृशस्य द्विवचनस्य ग्रहणम् अत्र भवान् करोति? उच्यते अन्वर्थग्रहणम्। उच्यते इति वचनम्, उच्यते इति वचनम्, द्वयोः अर्थयोः वचनं द्विवचनम्। तो द्वयोः अर्थयोः वचनं द्विवचनं यदा एवं रूपेण एतस्य विग्रहः क्रियते, समासो वा क्रियते, तर्हि अत्र द्विवचन शब्दस्य द्व्यर्थः इति कथनं भवति, स्वयमेव भवति। एवं एतद्विषये कैयटः अत्र अतीव सम्यक्तया एतस्य विचारं विदधाति। सः कथयति इयम् आचार्यस्य द्व्यर्थता अभिमता। अर्थात् अत्र आचार्यः अत्र अन्वर्थग्रहणं द्विवचन शब्दस्य विधाय दन्तोष्ठस्य पाणिपादस्य अस्माकं च देवदत्तस्य इत्यादिषु स्थलेषु तत्र द्विवचनत्वं तु नास्ति, किन्तु द्व्यर्थता वर्तते। इयम् आचार्यस्य द्व्यर्थता अभिमता। यह दन्तोष्ठस्य पाणिपादस्य इति किमस्ति? तत्र समूहः वर्तते, समूहः समासार्थः। कथं भूतः समूहः? तिरोहितावयवभेदः। तत्र अवभेदः तिरोहितः वर्तते। तत्र एतस्यां वृत्तौ अभेदैकत्वसंख्योपादित्वात् वर्तिपदस्य परित्यक्तभेदाङ्गीकृता भेदलक्षणैकत्वसंख्या दन्तोष्ठलक्षणार्थद्वयाश्रया अत्र द्व्यर्थता वर्तते। तां द्व्यर्थताम् आदायैव अत्र स्निग्ध शब्दात् तरप्रत्ययः भवति। यदा तु इतरेतरयोगद्वन्द्वः क्रियते तदा तु अवयार्थ भेद सद्भावात् द्व्यर्थता नास्ति इति तरप्रत्ययः न भवति। यथा प्लक्षन्नगरोधानां प्लक्षाः स्निग्धतमा, तो प्लक्षन्नगोधानां प्लक्षाः स्निग्धतमा अत्र इतरेतरद्वन्द्व समासे अत्र बहुत्वम् अपेक्षितं वर्तते।
बहुत्वं विवक्षितं वर्तते इति कृत्वा व्यर्थता तत्र नास्ति। अतः तत्र तरप् प्रत्ययः न भवति, अपि तमः प्रत्ययः भवति। अतः स्निग्धतमाः इति प्रयोगः भवति। प्लक्षनृगोधानां प्लक्षाः स्निग्धतमाः इति प्रयोगः भवति, स्निग्धतराः इति प्रयोगः न भवति। अस्माकं च देवदत्तस्य इति कथं स्यात् उच्यते। अत्रापि अर्थद्वय सद्भावात् अस्ति द्व्यर्थत्वम्। एवं सांकाशिकानां च पाटलिपुत्रकाः विरूपतमाः इति अपरिक्त भेदाः समूहिनः अत्र शब्देन प्रत्यायन्ते, न च राशिद्वयापेक्षा द्व्यर्थता शब्देन प्रतिपादिता। राशिद्वयस्य अप्रयोगात्, यतो राशिद्वयस्य प्रयोगः एव न वर्तते, अतः द्व्यर्थत्वाभावात् तत्र तरप् प्रत्ययः न भवति। अथात्र यथश्च निर्धारणमिति कथं षष्ठी भवति। अत्र यावता पंचमी विभक्ति इति पंचम्या तद्वादेन अत्र भवितव्यम्। उच्यते अत्र दोषः नास्ति, सर्वत्रैव निर्धारणे विभागः भवत्येव। अतः विभक्तिग्रहण सामर्थ्यात् यत्र विभाग एव शब्देन प्रतिपाद्यते स एव पंचम्याः विषयः भवति, स एव च विभज्योपपद निमित्तस्य प्रत्ययस्य माथुरा पाटलिपुत्रकाढ्यतरा इत्यादिभूताः प्रयोगाः वर्तन्ते। समुदाय शब्द प्रयोग तो गवाम कृष्णा संपन्न क्षीरतम इत्यमादौ विभागा विभाग संभवात् अत्र पंचमी नास्ति, अतः तत्र प्रत्ययोपि न भवति। एवं निर्धारणाश्रये षष्ठी सप्तम्यो भवतः यस्मिन् निर्धार्यते यश्च एकदेशः निर्धार्यते एवं अत्र भवति। अग्रे तावत् अत्रैव विचारः प्रवर्तते यत् अत्र समुदाय शब्द प्रयोगे गवाम कृष्णा संपन्न क्षीरतम इत्यादो विभागा विभाग संभवात् तत्र पंचमी नास्ति, अतः तरप् प्रत्ययोपि नास्ति। निर्धारणाश्रये तु षष्ठी सप्तम्यौ एतौ उभेपि विभक्त्यो भवतः। यस्मान् निर्धार्यते यश्चैकदेशः निर्धार्यते, यश्च निर्धारण हेतु एतत्रय सन्निधाने। यस्मान् निर्धार्यते यश्चैकदेशः निर्धार्यते यश्च निर्धारण हेतु इति त्रयः भवन्ति। तो तत्रय सन्निधाने निर्धारणं भवति। तो तत्रैव षष्ठी समास प्रतिषेधः, अत्र षष्ठी समास प्रतिषेधः भवति। ये तु नागानाम् उत्तमः नागोत्तमः इति त्रय सन्निधानाभावात् संबंध सामान्ये षष्ठी अत्र वर्तते, अतः अत्र समासः भवति। सांकाश्यानां पाटलिपुत्रकाणां च पाटलिपुत्रकाः अभिरूपतमाः इत्यत्रापि शब्देन समुदायस्य प्रतिपादनात् विभज्यमानस्य निरुपादानात् अत्र विभागा विभाग सद्भावात् ही विभाग विषयकार भावाः, अर्थात् अत्र किं भवति यत् सांकाश्यानां पाटलिपुत्रकाणां च पाटलिपुत्रकाः अभिरूपतमाः इत्यत्रापि शब्देन समुदायस्य प्रतिपादनात् विभज्यमानस्य द्विरूपादानात् विभागा विभाग सद्भावात् विभाग विषय कार्य विभाग विषय कर्तकार्यस्य अभावः भवति। तो एवं प्रत्योग्यपेक्षत्वात् प्रकर्षस्य विप्रकर्षे आक्षिप्ते विभज्य ग्रहणात् इहापि अवधारणम् आश्रीयते। तेन समुदाय शब्दः उच्चार्यमाण समुदाय शब्दे उच्चार्यमाणे विभज्योपद निमित्तक प्रत्यय प्रसंगः अत्र जायते। तो एवं एतस्य अत्र भाष्य ग्रंथस्य विचारः अत्र कृतः वर्तते। विभज्यमान इत्यस्य निर्धार्यमाणस्य निर्धारणावधिकोटौ अपि उपादानात् समुदायरूपेण विभागस्य प्रत्येक रूपेण च विभागस्य सद्भावः एतस्य तात्पर्यम् अत्र भवति।
स्वतः प्रयोग्यपेक्षत्वात् प्रकर्षस्य विभागे आक्षिप्ते इति पाठः अत्र करणीयः। एवं अत्र नागेशोऽपि कैयटग्रन्थम् अत्र दृष्टवान्। अग्रे तावत् एतस्मिन् विषये कश्चन एकदेशीयः स्वीयं समाधानं प्रस्तौति। तर्वीयसूनोः एकद्रव्यस्य उत्कर्षापकर्षयोरुपसंख्यानम्। तर्वीयसूनोः एकद्रव्यस्य उत्कर्षापकर्षयोः उपसंख्यानं कर्तव्यम्। परुद्भवान् पटुरासीत् पटुतरश्चैषमः। पूर्वकाले भवान् पटुः आसीत्, एतस्मिन् काले भवान् पटुतरः सञ्जातः। परुद्भवान् पटुरासीत् पटुतरश्चैषमः। तो अत्र तर्वीयसूनोः एकद्रव्ययोऽपि यत्र उत्कर्षः अपकर्षः तत्र उपसंख्यानं करणीयम्। अत्र पटुतरः चैषमः इति प्रयोगः अत्र भवितुमर्हेत्। कैयटोऽपि तद्विषये कथयति। पाटवस्य अतिशयेऽपि प्रत्योग्योपेक्षतात् प्रकर्षस्य स एव अयम् इति प्रत्यभिज्ञानात् गुणिनः एकत्वात् तस्यै प्रतियोगित्वायोगात् प्रकर्ष प्रत्ययस्य अप्रसंग। प्रकर्षस्य प्रत्ययस्य प्रसंग अर्थात् प्रत्ययः न स्यात् एकस्य एव सत्त्वात्। अतः एतस्य समाधानं कीदृशं भवेत् इति विषये अत्र भाष्यकारः समाददाति। सिद्धं तु गुणप्रधानत्वात्। सिद्धमेतत्। कथं सिद्धमेतत्? गुणप्रधानत्वात्। गुणप्रधानः अयं निर्देशः वर्तते। गुणान्तरयोगात् च अन्यत्वं भवति। अन्यस्य गुणस्य सम्बन्धात् तद् अन्यं भवति, तदेव न भवति। अतः सिद्ध अत्र एतत् सिद्धमेतत् गुणप्रधानात्, अर्थात् अत्र गुणस्य प्रधानता अत्र भवति। गुणप्रधानः अयं निर्देशः क्रियते गुणान्तरयोगात् च अन्यः भवति। तद्यथा तमेव गुणान्तरम् उक्तं तत्र गुणान्तर संयोगात् अन्यत्वं भवति। तथा तमेव गुणान्तरयुक्तं वक्तारो भवन्ति अन्यो भवान् संवृत्तः। तो अत्र गुणप्रधानस्य सत्त्वात् तादृश कथनं भवति। यदा कश्चन तत्र वदति यस्य तस्य गुणान्तरं दृष्ट्वा अन्यः भवान् संवृत्तः, भवान् तत्र भवतः यत् स्वरूपं पूर्वभास तादृशं स्वरूपं साम्प्रतं नास्ति इत्यर्थः। अतः भिन्नता आयाता। तो अत्र उभयोः पूर्वकाल परकालयोः स्वरूपयोः अत्र परं यद् रूपं वर्तते तत्र पटुतरं स्वरूपं भवति इति कृत्वा अत्रापि भवतु अर्हति अत्र प्रत्ययः। यद्यपि शब्देन गुणी प्राधान्येन उच्यते तथापि गुणाश्रय प्रकर्ष निमित्तत्वात् प्रत्योत्पत्तेः तां प्रति गुणस्य प्राधान्यम् आश्रित्य गुणप्रधानत्वात् इति भगवता भाष्यकारेण कथितं। तत्र गुणभेदेन गुणिनोः भेदारोपात् अत्र भेदाश्रय प्रकर्ष निमित्तः प्रत्ययः अत्र सिद्धः भवति इति तात्पर्यमाह। अत्र कैयटः सिद्धं तु गुणप्रधानत्वात् अस्ति एतस्य भाष्यस्य। अधुना अपरं सूत्रं वर्तते अजादि गुणवचनादेव। अजादि गुणवचनादेव इत्यस्य किं तात्पर्यं भवति? अत्र एतद्विषये वदति तावत् काशिकाकारः। इष्ठन् इयुसुनौ अजादि सामान्येन विहितौ तयोः अयं विषय नियमः क्रियते गुणवचनादेव भवतः तौ न अन्यस्मात्। पटीयान् लघीयान् पटिष्ठः लघिष्ठः इति पृथक् सूत्रं वर्तते। अत्र प्रतिपादयति काशिकाकारः यत्र अत्र चत्वारः प्रत्ययाः कथिताः। के चत्वारः प्रत्ययाः कथिताः वर्तन्ते? तत्र तरप्रत्ययः, तमप्रत्ययः,
इष्ठन् प्रत्ययः ईसुन् प्रत्ययः इति चत्वारः प्रत्ययाः अतिशयार्थे कथिताः वर्तन्ते। यथा तत्र सूत्रमपि वर्तते। तत्र पूर्वमस्ति अत्र यत् सूत्रं पूर्वं कथितमस्ति अतिशायरे तविष्ठिनौ। अत्र तमप्रत्ययः इष्ठन् प्रत्ययस्य कथितः वर्तते। अग्रे तावत् अत्रैव विभज्योपपदे द्विवचन विभज्योपपदे तरवीयसुनौ तरप्रत्ययः ईसुन् प्रत्ययः आहत्य चत्वारः प्रत्ययः भवन्ति। तत्र द्वौ प्रत्ययौ हलादौ वर्तेते तमप्रत्ययः तरप्रत्ययः। द्वौ च प्रत्ययौ अजादौ वर्तेते ईसुन् प्रत्ययः इष्ठुन् प्रत्ययश्च। फलतः अत्र अजादौ अजादि एतौ प्रत्ययो भवतः इष्ठन् प्रत्ययः ईसुन् प्रत्ययः। तो एतौ प्रत्ययौ सामान्येनैव विहितौ भवतः अत्र प्रातिपदिकात् अतिशयार्थे। तयोः अयं विषय नियमः क्रियते यत् एतौ प्रत्ययौ अजादौ एतौ प्रत्ययौ गुणवचनादेव भवतः अर्थात गुणवाचकादेव भवतः न अन्यस्मात्। तेन अत्र अतिशयेन पटुः पटीयान् अतिशयेन लघु लघीयान् अतिशयेन पटुः पटिष्ठः अतिशयेन लघु लघिष्ठः इत्येवम् अत्र गुणवाचकः यः पटुशब्दः लघुशब्दः तस्मात् भवति। तर्हि अत्र पाचकतरः पाचकतमः इत्यत्र न स्यात् येन भवतः इति एतस्य कथनस्य आशयः। एवकारः इष्टतः अवधारणार्थः प्रत्ययनियमोऽयं न प्रकृतिनियमः। एवकारः यः कथितः वर्तते सः इष्टतः अवधारणार्थः तर्हि कस्य नियमं करोति? प्रत्ययनियमं करोति। एतस्मात् अयमेव प्रत्ययः। किन्तु अस्मादेव प्रकृतेः कार्यं भवति अस्मात् न भवति एवं रूपेण तत्र निर्णयं न करोति। तेन पटुतरः पटुतमः इत्यपि जायते। एवं काशिकाकारः एतत् सूत्रं व्याख्याति। एतद् विषये अत्र कथनं भवति भाष्यकारस्य यत् अजादि गुणवचनादेव इति सूत्रे एवकारस्य किं प्रयोजनं वर्तते? कथम् एवकारः? सूत्रम् एतदेव स्यात् अजादि गुणवचनादेव इति कथनस्य किं तात्पर्यम् इति प्रश्नः। भाष्यकारः तत् समादधाति नियमार्थः। एवकारार्थः किमर्थः? नियमार्थः। पुनः तत्र भाष्यकारः शङ्कते नैतदस्ति प्रयोजनं। नियमार्थः प्रयोजनम् एतस्य न वर्तते। सिद्धे विधि आरभ्यमाणः अन्तरेणैव एवकारं नियमार्थो भविष्यति। तो अत्र आरभ्यमाणः विधि सिद्धे विधि आरभ्यमाणः एवकारं विनैव नियमार्थः भविष्यति। कथम् एवं भूतः प्रयोगः दृश्यते? इष्टतः अवधारणार्थः तर्हि यथैवं विज्ञायेत अजादि गुणवचनादेव। तर्हि एतद् विषये वक्तुं शक्यते। किं वक्तुं शक्यते? तो अत्र कथनस्य आशयः वर्तते यत् इष्टतः अवधारणार्थः तर्हि अत्र इष्टतः अवधारणं भवति यथैवं विज्ञायेत अजादि गुणवचनादेव भवति। अर्थात् यः अजादि प्रत्ययः इष्ठन् प्रत्ययः ईसुन् प्रत्ययः तो एतौ प्रत्ययौ गुणवाचकादेव भवतः सर्वेभ्यो न भवतः।
नैवं विज्ञायति अजादि एव गुणवचनमिति एव पिनुज्यते अजादि एव गुणवचनात् अजादि एव गुणवचन एवं तत्र न भवति किंच न्याय किंच स्यात् अर्थात् न व्यंजनादि गुणवचनात् स्याताम् गुणवचन से गुणवचनात् साम्यता न करणीयः अत्र विवादिनः एवं रूपेण अत्र सूच्यते। तो इत्थम् एतस्य तात्पर्यम् अत्र कथितं भगवता भाष्यकारेण। अत्र प्रदीपकारोऽपि किमपि नवीनं नैव व्याख्यातवान् भाष्यग्रन्थमेव अत्र समर्थितवान्। अग्रे तावत् सूत्रं वर्तते प्रशस्यस्य श्रः इति सूत्रमस्ति। एतत् सूत्रस्य विषये कैयटः समादधाति यत् प्रशस्य शब्दस्य श्र इति अयम् आदेशः भवति अजाद्योः प्रत्यययोः परतः। अर्थात् अयम् आजादः क्षम्यताम् अयं प्रशस्य शब्दः यः वर्तते तस्य श्रो इति अयम् आदेशः भवति कथं कदा भवति अजाद्योः प्रत्यययोः परतः अजाद्योः प्रत्ययोः परतः। तो अजादौ अजादि यौ द्वौ प्रत्ययौ अत्र भवतः एकः इष्ठन् प्रत्ययः अपरः ईयसून् प्रत्ययः। तो अनयोः प्रत्ययोः परयोः प्रशस्य शब्दस्य स्थाने श्रो इति आदेशः भवति। एवं एतस्य सूत्रस्य तात्पर्यम् अजादि इति प्रकृतस्य सप्तमी विभक्तिर्विपरिणम्यते। अत्र यद्यपि पूर्वसूत्रे अजादि इति अत्र प्रथमा विभक्त्यन्तं पदं वर्तते द्विवचनं वर्तते द्विवचने प्रथमा विभक्तेः द्विवचनस्य रूपम् अजादि इति किन्तु अत्र सप्तम्या विपरिणम्यते। अतः अजादि इति प्रकृतस्य सप्तमी विभक्तिर्विपरिणम्यते इति काशिकाकारः वदति। पुनः शङ्कतेऽपि ननु च प्रशस्य शब्दस्य अगुणवचनत्वात् अजादि तत्र संभवतः तादृशः नास्ति। तो एवं अग्रे उच्यते ननु च प्रशस्य शब्दस्य अगुणवचनात्वात् अजादि न संभवतः यतोहि प्रशस्य शब्दः गुणवाचकः नास्ति। अतः अत्र इष्ठ प्रत्ययः ईवसन् प्रत्ययः अत्र न भवतः। तदा उच्यते एवं तर्हि आदेश विधान सामर्थ्यात् तद्विषयः नियमः अत्र न भवति यत् अजादि गुणवचनादेव स्यात् इति नियमः न करणीयः। एवं उत्तरेष्वपि सर्वेषु योगेषु एवमेव करणीयं यत्र तत्रापि एवं अत्र तादृशी अत्र व्याख्यैव न अत्र विधेया ननु प्रशब्दस्य गुणवचनत्वात् अजादि न संभवतः। एवं तर्हि आदेश विधान सामर्थ्यात् तद्विषयः नियमः अत्र न भवति यत् गुणवचनादेव भवतु इति नियमः न भवति। एवं उत्तरेष्वपि सूत्रेषु तथैव निर्देशः करणीयः। सर्वे इमे प्रशस्याः अयम् येषाम् अतिशयेन प्रशस्यः श्रेष्ठः उभौ इवौ प्रशस्यौ अयम् अनयोः अतिशयेन प्रशस्यः इत्येव रूपेण तत्र तस्य स्वरूपं तिष्ठति। तो इत्थम् अग्रे तावत् वदति भाष्यकारः उभौ काशिकाकारः उभौ अपि इवौ प्रशस्यौ अयम् अनयोः अतिशयेन प्रशस्यः अतः श्रेयान् इति रूपं भवति। अत्र येषुन् प्रत्ययः भवति प्रशस्य शब्दात् प्रशस्य शब्दस्य तः श्रो इति आदेशः तेन श्रेयान् इति शब्दो निष्पद्यते। अयम् अस्मान् एवमेव अत्र श्रेयः शब्दः यः आसीत्
तो अत्र एवं अग्रे चिंतते यत् प्रकृत्यैकाचिति प्रकृतिभावात् श्रः शब्दस्य टिलोपस्य टिलोप यस्य इति लोपो न भवता। तो एवं काशिका दृष्ट्या एतस्य ग्रन्थस्य विचारः भवति। अधुना तावत् वयं भाष्यदृष्ट्या प्रशस्त्यस्त्रः इति सूत्रविषये विचारयामः। इदम् अयुक्तं वर्तते। प्रश्नः भवति किमत्र अयुक्तं? तदा उच्यते अजादि गुणवचनादेव इति यत् कथनं वर्तते। तो इत्युक्त्वा अगुणवचनानामपि अजाद्योः आदेशः उच्यन्ते। तत्र दोषः उच्यते नैष दोषः। एतदेव ज्ञापयति भवतः एतेभ्यः अगुणवचनेभ्योऽपि अजादि इति। एतेभ्यः अगुणवचनेभ्यः अपि अजादि अर्थात् इष्टर्ये श्लो इति प्रत्ययो भवतः। यदम अजाद्योः परतः आदेशांशास्ति एवमपि तयोः इति वक्तव्यं स्यात्। कथमिति? अत्रापि यदि पुनः विधिर्ज्ञायेत नैव शक्यं व्यंजनादि ही न स्याताम्। एवं तत्र शक्यं यदि व्यंजनादि न स्याताम्। अतः उपाधीयानां च संकरः स्यात् पुनः विधानात् अजाद्योः। अग्रे उच्यते न चैते विशेषः अनुवर्तेरन्। अत्र विशेषः एतस्य तत्र अनुवर्तनं भवेत्। उच्यते यद्यपि एते अनुवर्तेरन् व्यंजनादि तर्हि न स्याताम्। एवं तर्हि आचार्य प्रवृत्तिर्ज्ञापयति भवता एतेभ्यः अगुणवचनेभ्यः अपि अजादि इति यदयम् अजाद्योः इति आदेशं शास्ति तेन अजाद्योरेव ग्रहणं तत्र करणीयं भवति। पुनः प्रश्नः वर्तते ननु चोक्तं तयोः इति वक्तव्यम् इति भवतः कथनं वर्तते। तो तयोः इति वक्तव्यं तो तर्हि वक्तव्यं वा न वा वक्तव्यम् इति विषये यः प्रश्नः तत्र विषये भाष्यकारः कथयति न वक्तव्यं। प्रकृतम् अजादिग्रहणम् अनुवर्तते। अजादिग्रहणम् अनुवर्तते। क्व प्रकृतम् अजादि गुणवचनादेव इति सूत्रात् एव अत्र अजादि इति शब्दस्य अनुवृत्तिर्जायते। तद्वै प्रथमादृष्टं सप्तमीदृष्टेन चेह अर्थः अर्थात् विभक्ति परिणाम तत्र अजादि गुणवचनात् अत्र विभागः संजातः। अतः अत्र किं करणीयम्? तो अत्रापि यत् आचार्यः अत्र पठति यत् भवतः एतेभ्यः गुणवचनेभ्यः अपि अजादि इति यदयम् अजाद्योः इति आदेशं शास्ति तेन अत्र ज्ञायते। पुनः अत्र भवति ननु चोक्तं तयोरिति वक्तव्यम् इति। तस्य विषये किं करणीयम्? उच्यते न वक्तव्यं। प्रकृतम् अजादिग्रहणम् अनुवर्तते। क्वच प्रकृतं तो अजादि गुणवचनादेव अत्रापि अनुवृत्तिर्भवति। तद्वै प्रथमादिष्टं सत्वे देशेन च अत्र प्रयोजनं वर्तते। तदा उच्यते अत्र एतद्विषये अर्थविभक्ति परिणीयांसो अर्थविभक्ति विपरिणामो भविष्यति। अर्थात् विभक्ति परिणाम भविष्यति। अर्थात् विभक्ति परिणामः वर्तते। यथा उत्थानि अत्र उच्यते ननु चोक्तं तयोरिति वक्तव्यम् उच्यते न वक्तव्यं। प्रथम अजादिग्रहणम् अनुवर्तते। क्व प्रकृतम् अजादि गुणवचनादेव तद्वै प्रथमादृष्टं वर्तते। सप्तमी दृष्टेन च इह प्रयोजनं वर्तते। अर्थात् विभक्ति परिणामः अत्र भविष्यति। तद् यथा उच्चानि देवदत्तस्य गृहाणि आमन्त्रस्वैनम् इति देवदत्तम् इति गम्यते। अर्थात् तत्र
आमन्त्रयस्व इति क्रियापदम् आदाय तत्र द्विवचनं क्रियते। एवमेव तत्र पुरस्तात् षष्ठीं दृष्टं सदर्थात् प्रथमादिष्टम् अत्र द्वितीयार्थं च निर्दिष्टं वर्तते। अतः अत्र तत्कार्यं जायते। एवमेव अत्र है उच्चारि देवदत्तस्य गृहाणि आमन्त्रस्य एनं देवदत्तम् इति गम्यते। देवदत्तस्य गावः अश्वाः हिरण्यम् आढ्यो वैधवेयः देवदत्तः इति गम्यते। अत्र पुरस्तात् षष्ठीं दृष्टं सदर्थापि पुरस्तात् प्रथमादृष्टं सदर्थात् सप्तमी निर्दिष्टम् अत्र भविष्यति। तो एवं रूपेण एतस्यापि सूत्रस्य सम्यक् व्याख्यानं भगवता भाष्यकारेण विहितम् अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।